विष्णुपंजर स्त्रोत्र ओम अश विष्णुपंजरस्त्र महामंत्र नारद ऋषि अन्ष्टुपछंदु देवता अहम बीज सोहम शक्ति ओं ह्रीं कीलक मम जपे विनियोग नारद ऋषि नमः मुखे श्री विष्णु देवताए नमा हृदय अहम बीजु सोहम शक्ति पादयु ओं ह्रीं कीलक्रे ओं ह्रैं ह्रौ ह्रम ओं ह्रम नमः ओं ह्रीं तर्जनीभ्यां नम ओं ओम मध्यामाभ्याम ओं ह्रैमनानाम्यां नम ओं ह्रौ कनिष्ठाख्याभ्या ओम भ्रः करतल करपृष्ठाभ्याम् नमः इति करअन्यासः ओम राम हृद्याय नमः ओम रेम शिरसे स्वाहा ओम रोम सिखाय वषट् ओम रेम कवचाय हुं ओम रोम नेत्रत्रयाय वषट् ओम ह्रास्त्राय फट इति अज्ञान्यासः अहम् बीजं प्राणायामं मन्त्रत्रयैण कुरयात् ध्यानम् परं परस्मात् प्रकृतेर्नादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जदेघनाथम् ॐ विष्णु दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रूनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्माणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं निरणाम् पादौ रक्षतु गोविन्दौ जङ्घे चैव त्रिविक्रमः उरुमे केशवः पातु कटी चैव जनार्दनः नाभिं चैव अच्युतः पातु गहं चैव तु वामनः उदरं पद्मनाभस्य पृष्ठं चैव तु माधवः वामपार्श्व्यं तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवै वासुदेवस्य हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहकृष्णस्य मुखमण्डलं माधवाकर्णमूले तु ऋषिकेशश्च नाशिके नेत्रे नारायणो रक्षे ललाटं गरुणध्वजः कपोलौकेशवो रक्षे सर्वतो सर्वतोदिशं श्रीवत्स अङ्कस्य सर्वे सामाङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहस्य नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायाव्यां च जनार्दनः गदाधरस्तु कौबेर्यामीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धा सर्वगात्रे सुप्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरा मही तले राज पथे घोरे शत्रु संकटे नदीषु चैव चोर व्याग्रभेश डाकनी जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवता सर्वा ब्रह्मा विष्णु महेश्वर जले वराह स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वथा पातु केशवा दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमा पन्धानं दुर्गमं रक्षेत सर्वमेव जनार्दनः रोगविघ्नहतैष्व ब्रह्मा गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृष्लीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनम् विद्या लिद्या मोक्षा लति आर्तिम विष्णुस्त्रोतापदा यसत्द पठते स्त्रोत्र विष्णुपंजर मुतम मुच्यते सर्वेभ्यो विष्णुलोक सगक्षति गोसहस्रफल तस् वाजपे सत्य च अस्वेघसहस्रस्थम प्राप्नि मानव सर्वकाम लभेदश पठान्नात्र संशय जले विष्णु विष्णुस्थले विश्नु पर्वतमस्तके ज्वालामालाकुले विष्णु सर्वं विष्णुमयं जगत् इति श्रीब्रह्माण्डपुराणे इन्द्रनारदसंवादे श्रीविष्णुपञ्जरीस्तोतं सम्पूर्णम्